अन्नदाता सुखी भव अन्नदाता सुखी भव देवराज्यसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्ति तं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिबास्परं भवाद्वितारकम्परं नीलकण्ठमीचितार्ददायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्ष काशिकापुरादिनाथ कालवैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम् काशिकापुरादिनाथ भुक्तिमुक्तिदायकं मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेम किङ्किनीलसड्घटिं काशिकापुरादिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभ ङ्गमण्डलं काशिकापुरादिनाथ कालभैरवंभजे रत्नपादुकाप्रभाभिरामपादयुक्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्टमोक्षनं काशिकापुरादिनाथ कालभैरवंभजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदा नायकं कपालमालिकादरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पटन्ती ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोपकोपतापनाशनं ते प्रयान्ति कालभैरवाग्निसन्निधिं ते प्रयान्ति कालभैरवाग्निसन्निधि